गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु अत्रापि अन्योपि सन्देहः अस्ति। अस्तु नाम अग्रे वक्ष्यामः। आत्मा इति आत्मनः स्वरूपं वर्ण्यते भाष्ये। आप्नोतेः अत्तेः अततेर्वा परः सर्वज्ञः सर्वशक्तः अशनायादि सर्वसंसारधर्मवर्जितः नित्यशुद्धबुद्धिमुक्तस्वभावः अजः। अजः इत्युक्ते जन्मरहितः। यदा जन्मैव नास्ति अजरः अजरोपि अजः इत्यनेनैव सर्वं सिद्ध्यति। अजः इति एकेनैव शब्देन आत्मनः नित्यत्वं सतःसिद्धत्वं सिद्ध्यति। पुनः तस्य अजरादिकं न वक्तव्यमेव। तथापि स्पष्टीकरणाय स्पष्टार्थम् एते गुणाः मूलगुणे निवर्तिते सति अन्यगुणानां प्रसक्तिरेव नास्ति, प्रसक्तिरेव न भवति। किन्तु मूलगुणस्य निषेधानन्तरमपि अन्यगुणाः अप्राप्ताः अपि निषिध्यन्ते। स्पष्टार्थं किमर्थं तथा क्रियते? स्पष्टार्थं जरा नास्ति इत्युक्ते स्थूलदेहो नास्ति, अजः नास्ति इत्युक्ते जन्मैव नास्ति, अमरः इत्युक्ते मरणमिल्ल, मरणं नास्ति इत्युक्ते देहवियोगो नास्ति। देहाद्वियोगः, देहेन सम्बन्धः जन्म, देहाद्वियोगः मरणम्, एवमेव खलु। देहेन सम्बन्धः जन्म, देहाद्वियोगः मरणं। तस्य देहाद्वियोगो नास्ति, देहेन सम्बन्धोऽपि नास्ति। देहेन सम्बन्धः अविद्याकल्पितः, द्वैतिनो मन्यन्ते कर्मकल्पितः। कर्मनिमित्तः देहसम्बन्धः, देहसम्बन्धं वस्तुतः एव ते मन्यन्ते, किन्तु कर्मनिमित्तं सम्बन्धं मन्यन्ते। वयं कर्मनिमित्तं अद्वैतिनां पक्षे देहसम्बन्धः किन्निमित्तः? आत्मनः देहसम्बन्धः किन्निमित्तः? आत्मनः देहसम्बन्धः कर्मनिमित्तो न भवति, अज्ञाननिमित्त एव। अज्ञाननिमित्तदेहसम्बन्धः। तर्हि कर्मणस्थानं किं? देहविशेषस्य सम्बन्धः एव कर्मनिमित्तः। अत्र पश्य, सामान्यदेहसम्बन्धः देहविशेषसम्बन्धः इति भेदो अस्ति। सामान्यदेहसम्बन्धः अविद्यानिमित्त एव। अविद्ययैव किमुच्यते? पुरुषत्वं प्राप्नोति। जीवत्वमित्युक्ते इण्डिविजुवल् भवति, individuality. That individuality is देहनिमित्तः। एकस्मिन् देशे एकस्मिन् काले विद्यमानः एव इंडिविजुवल् भवति, पुरुषविशेषो भवति। तस्य पुरुषत्वम् इंडिविजुवल्, पुरुषशब्दः परमात्मन्यपि प्रयुज्यते, जीवभावे अपि प्रयुज्यते। अथवा व्यक्तिः इति शब्दः सामान्येन तथा न प्रयुज्यते। अस्तु नाम व्यष्टिपुरुषः, व्यष्टिपुरुषत्वं व्यष्टिपुरुषत्वं देहनिमित्तमेव। व्यष्टिपुरुष इत्युक्ते कुत्रचित् देशविशेषे कालविशेषे गुणविशेषेण वर्तमानः, देहविशेषेण देहेन वर्तमानः। अहम् अत्रास्मि इति यदा अनुभवो जायते देशसम्बन्धो भवत्येव। तत्र देशसम्बन्धः कालसम्बन्धः। अधुना अस्मि अत्र अस्मि, इल्ली ईग। अधुना अस्मि अत्र अस्मि इति यो अनुभवो जायते स अनुभवः व्यक्तित्वकृतः, ड्यू टू इंडिविजुवालिटी। तत्र मनुष्यदेहो वा पशुदेहो वा देवतादेहो वा तन्कर्मनिमित्तः। सामान्यतया इंडिविजुवालिटी इज ड्यू टू अज्ञान। पर्टिक्युलर बॉडी देहविशेषः कर्मनिमित्तः, देहविशेषः कर्मनिमित्तः। व्यष्टिपुरुषत्वं तु अज्ञाननिमित्तम्। अज्ञाननिमित्तं इंडिविजुवालिटी भवति, देहविशेषस्तु कर्मनिमित्तः। एवम् अद्वैतिनां पक्षे ते तु स्थूलदेहसम्बन्धः कर्मनिमित्तः, किञ्चित् अज्ञाननिमित्तमपि मन्यन्ते। अज्ञानं किमुच्यते? अभिमानमेव मन्यन्ते। अभिमानमित्युक्ते अध्यास एव। ते अपि किञ्चित् अभिमानं मन्यन्ते। अभिमानम् एव अज्ञानम्, अध्यासः। अण्ड् कर्म च
कर्मणा अभिमानं जायते इति मन्यन्ते. कर्मणा अभिमान ಅಂದರೆ यद्यपि देहोऽहम् इति स्थूलदेहोऽहं मनुष्योऽहम् इति अभिमानं जायते तदभिमानं कर्मनिमित्तमिति. कर्मणा अभिमानं जायते किम्? अज्ञानं तु अज्ञानवृत्तिः, मिथ्याज्ञानं, भ्रान्तिः. कर्मणा भ्रान्तिर्जायते इति अद्वैतिनां पक्षे नास्ति. भ्रान्त्या कर्म करोति. कर्तृत्वभोक्तृत्वं कर्मनिमित्तं न भवति. कर्तृत्वभोक्तृत्वम् अविद्या प्रत्ययः, तत् मिथ्याप्रत्ययः, तप्पु तिಳುವಳಿಕೆ. तन्निमित्तं कर्माचरति, कर्मणः फलम् अनुभवति. किन्तु कर्मणा अध्यासो अथवा अभिमानं देहाभिमानो न जायते. देहाभिमानं कर्मनिमित्तं न जायते. देहाभिमाने सति कर्म आचरति, कर्मफलम् अनुभवति. अत्र पश्य, देहाभिमानं तु मिथ्याज्ञानमेव. तत् मिथ्याज्ञानं ज्ञानेन नश्यति. तत् अज्ञानं तु स्वाभाविकं, न तु कर्मनिमित्तं. स्थूलदेहाभिमानमपि अज्ञानमेव, सूक्ष्मदेहाभिमानमपि अज्ञानमेव. एवं सर्वमपि अज्ञाननिमित्तमेव इति वयं मन्यामः. ते द्वैतिनो मन्यन्ते स्थूलदेहाभिमानमेव अज्ञानं, सूक्ष्मदेहाभिमानम् अज्ञानं न भवति, तत्तु स्वरूपमेव. सूक्ष्मदेहाभिमानम् आत्मस्वरूपमेव. अत एव सूक्ष्मदेहो नाम सूक्ष्मदेहः अन्तःकरणम् आत्मतः पृथक् न भवति. अन्तःकरणं तस्य उपाधि न भवति, तत् स्वरूपमेव. अन्तःकरणे अशुद्धान्तःकरणम् उपाधि, शुद्धान्तःकरणं तु आत्मस्वरूपमेव. एवम् अन्तःकरणस्य शुद्धाशुद्धिभेदं कुर्वन्ति. अशुद्धान्तःकरणं तु उपाधि इत्युक्ते तत् त्यक्तुं शक्यते इत्यर्थः. यत् त्यक्तुं शक्यते तद् स उपाधिः. शुद्धान्तःकरणं तु आत्मस्वरूपमेव. अत एव वैकुण्ठेपि शुद्धान्तःकरणेन सह वर्तते. शुद्धान्तःकरणं तस्य आत्मस्वरूपभूतमेव. आत्मतो भिन्नपदार्थो न भवति. वयं मन्यामहे सुषुप्ते एव नास्ति. सुषुप्ते शुद्धं वा अशुद्धं वा अन्तःकरणं नास्त्येव. एवं सति आत्मा अन्तःकरणरहितः शुद्धचिन्मात्रः. आत्मा अन्तःकरणरहितः, शुद्धं वा अशुद्धं वा कल्पितमेव, अध्यस्तमेव. ते मन्यन्ते शुद्धान्तःकरणं स्वरूपमेव, अशुद्धान्तःकरणम् अज्ञानमूलकम्. अशुद्धान्तःकरणं कर्म, एतत् सर्वम्. अत एव साधनेन किं भवति? कर्म नश्यति, अभक्ति अज्ञानं नश्यति, ज्ञानं जायते, भक्तिर्जायते, ईश्वरप्रीतिः शरणागतिर्जायते. तेन किं भवति? अशुद्धान्तःकरणं शुद्धं भवति. कर्मनाशे सति देहसम्बन्धो नश्यति. कर्मनाशे सति स्थूलदेहसम्बन्धः नश्यति. सूक्ष्मदेहसम्बन्धः सर्वथा न नश्यति, अखिलतया न नश्यति. अशुद्धान्तःकरणं शुद्धं भवति, तावदेव. अशुद्धेन सम्बन्धो नश्यति, शुद्धस्तु तिष्ठति इति. अस्माकं पक्षे तु अद्वैतिनां पक्षे शुद्धं वा अशुद्धं वा अन्तःकरणमेव. शुद्धं वा अशुद्धं वा अन्तःकरणम् अध्यस्तमेव. स्थूलदेहमपि अध्यस्तमेव. अत्र पश्य, स्थूलदेहे दैविध्यमस्ति. सामान्यस्थूलदेहं, स्थूलदेहः, विशेषस्थूलदेहः. सामान्यस्थूलदेहस्तु अविद्याकृतः, विशेषस्थूलदेहस्तु कर्मकृतः. अयं भेदः. आब्रह्मस्तम्भपर्यन्तं सर्वेषां देहः अस्त्येव. सूक्ष्मदेहोपि अस्ति, स्थूलदेहोपि अस्ति. आब्रह्मस्तम्भपर्यन्तं सर्वेषां. देहनिमित्तमेव तस्य व्यक्तित्वम् आप्नोति. व्यक्तित्वम् इत्युक्ते इण्डिविजुवालिटि. आब्रह्मस्तम्भपर्यन्तं सर्वेषाम् अस्ति. तत्र देशविशेषः, ब्रह्मलोकदेहः, ऋषेर्देहः, देवतादेहः, मनुष्यदेहः, पितॄणां देहः अथवा पशुपक्षादीनां देहः, कृमिकीटकादीनां देहः, नरकलोपयोगिदेहः इत्यादिकाः ये देहाः सन्ति, तत्र विशेषस्तु कर्मनिमित्तः.
एवं किल विशेषस्तु कर्मनिमित्तः अस्तु भाष्यं पठामि अत एव ते किं मन्यन्ते अजः जन्मरहितः जन्मरहितः इत्युक्ते आत्मस्वरूपेणैव जन्मरहितः जन्मरहितः इत्युक्ते कालरहितः इत्येव अर्थः कालातीतः कालातीतः इति स्वयं सिद्धः जन्म कुत्र भवति परिच्छिन्नस्यैव जन्म भवति परिच्छिन्न देशविशेषपरिच्छिन्नस्य अनन्तस्य जन्म कथम् अनन्त इत्युक्ते देशतोपि अनन्तः कालतोपि अनन्तः देशपरिच्छेदो नास्ति कालपरिच्छेदो नास्ति सर्वव्यापकः भवति सर्वव्यापकस्य कथं जन्म भवेत् न केवलं देशतः सर्वव्यापकः कालतोपि सर्वव्यापकः कालतोपि सर्वव्यापकः इत्युक्ते सदातनः सदा विद्यते सदा विद्यमानस्य जन्म कथं भवति जन्मैव न युज्यते एवम् अत एव अजः देन् अजरः किं कारणम् अद्य मया निद्रा आयाति अद्य किं कारणम् आश्चर्यं रात्रौ सम्यक् निद्रा अभूत् तथापि अधुना निद्रा आयाति किमपि औषधं गृहीतं वा न सामान्यजलमात्रं पीतं न किञ्चिदपि कारणं न जाने अद्य निद्रा किमर्थम् आयाति औषधं वा न औषधं प्रातः न गृह्यते रात्रावेव गृहीतम् अस्तु अजः अजरः इत्युक्ते देहस्य क्षीणावस्था देहस्य जीर्णावस्था जरा उच्यते स्थूलदेहस्य जीर्णावस्था इत्युक्ते दुर्बलता अंगानां दौर्बल्यम् अंगस्य शक्तेः ह्रासः एकैकशब्दस्य अर्थः अस्मत्शास्त्रे यथा सूक्ष्मतया विचार्य निश्चितः तथा अन्यत्र न दृश्यते वार्धक्यम् अथवा जरा इत्युक्ते को अर्थः स्थूलशरीरस्य शक्तेः ह्रासः अंगानां शैथिल्यं शिथिलता अंगानां शैथिल्यं शक्तेः ह्रासः अयं जरा उच्यते जरालक्षणम् अजरः तत्र जरा नास्ति इत्युक्ते स्थूलशरीरमेव नास्ति अमरः इत्युक्ते न म्रियते इत्युक्ते स्थूलशरीरेण वियोगो नास्ति स्थूलशरीरेण वियोगो नास्ति स्थूलशरीर एव नास्ति शरीरमेव नास्ति स्थूलशरीरमेव नास्ति इति तेन वियोगः किमर्थं पूर्वं वियोगः सदा संयोगपूर्वकः एव वियोगो भवति संयोगपूर्वकः वियोगो भवति संयोगाभावे वियोगः कुत्र संयोगपूर्वकः एव वियोगो भवति खलु संयोगाभावे वियोगः कुत्र अतएव अमरः अमृतः इत्युक्ते तस्य देहेन वियुक्तस्य देहाद्वियुक्तस्य पंचमी वक्तव्यं देहाद्वियुक्तस्य यज्जीवत्वमस्ति तस्य जीवस्य मरणं नास्ति स्वस्यापि मरणं नास्ति इत्युक्ते यावद् अंतःकरणसहितः जीवरूपेण तिष्ठति तस्य मरणमित्युक्ते नाशः न भवति यद्यपि जीवस्य नाशः कुत्रचिदपि अस्मत् शास्त्रेषु नोक्तः जीवस्य नाशः केवलं नास्तिकैरुच्यते बौद्धैरुच्यते जीवस्य नाशः बौद्धैरुच्यते नास्तिकैरुच्यते अत एव बौद्धान् केचन नास्तिकान् मन्यन्ते आत्मविषये ईश्वरोपि नास्ति इति मन्यन्ते ते बौद्धाः ईश्वरोपि नास्ति जगदपि नास्ति जीवोपि नास्ति अत एव जीवस्य जन्म किमर्थं जन्ममरणादिकं न सन्त्येव जन्ममरणादिकं नास्त्येव अत्र जीवस्य मरणं न जाने किं कारणमेव निद्रायात् जीवस्य मरणं
नाशः जीवस्य मरणमित्युक्ते नाशः नास्तिकाः वदन्ति नास्तिकाः अभ्युपयन्ति बौद्धाः अपि अभ्युपयन्ति जीवभावस्य नाशः अन्ये सर्वेपि जीवात्मनः आदौ स्थूलदेहत्यागं वदन्ति द्वैतिनः अद्वैतिनस्तु स्थूलदेहत्यागं तु पूर्वमेव उक्तं द्वैतिभिः अङ्गीक्रियते द्वैतिभिरुक्तं यक्तः स्थूलदेहत्यागः अङ्गीक्रियते सूक्ष्मदेहत्यागोऽपि मन्यन्ते सूक्ष्मदेहे सति को भेदो भवति सूक्ष्मदेहे सति को गुणः आयाति सूक्ष्मदेहे सति जीवस्य आत्मनः मरणं न भवति किन्तु परिणामो भवति निरन्तरपरिणामः भवति अन्तःकरणं सदा एकरूपं न तिष्ठति निरन्तरं परिवर्तनशीलः तत् परिवर्तनमेव मरणमुच्यते अद्वैतिभिः परिवर्तनमपि मरणमुच्यते परिणामः इत्युक्ते ते ये मन्यन्ते अंतःकरणसहितः ब्रह्मलोकं गच्छति जीवः ते यद्यपि जीवमुक्तपुरुषः इति मन्यन्ते वैकुण्ठप्राप्तः वैकुण्ठादिप्राप्तः अमरः इति मन्यन्ते किन्तु तत्र परिवर्तनशीलो भवति परिवर्तने सति स तु मृत्युः इति वक्तुं शक्यते परिवर्तनं मृत्युः इति मत्वा प्रवाहनित्यः यद्यपि ते नित्यः इति जीवः नित्यः इति मन्यन्ते तस्य नित्यत्वं न स्वरूपं किन्तु प्रवाहनित्यत्वं किन्तु अद्वैतिभिः तत्तु आत्मा कूटस्थनित्यः यावद् अन्तःकरणसमेतो भवति तावत् प्रवाहनित्यो भवति अन्तःकरणसहितः अन्तःकरणसमेतः एकरूपेण न तिष्ठति किञ्चित् परिवर्तनं जायते एव यदा अन्तःकरणात् सर्वथा विमुक्तो भवति चिन्मात्र तिष्ठति स कूटस्थनित्यः इति भेदः अत्र अमृतः इत्युक्ते कूटस्थनित्यः अमरः इत्युक्ते स्थूलदेहसम्बन्धरहितः अमृतः इत्युक्ते अन्तःकरणरूपपरिवर्तनं नास्ति अन्तःकरणस्य परिवर्तनं नास्ति कुतो नास्ति अन्तःकरणमेव नास्ति कूटस्थनित्यः न तु प्रवाहनित्यः कूटस्थनित्यः इति अभयः भयं कदा भवति द्वैताद्विभयं भवति उपनिषत् ब्रूते भयनिमित्तं किं भयकारणं तु द्वैतमेव द्वैतमित्युक्ते आत्मनः अन्यद् भवति चेत् तस्मात् बिभेति तस्मात् भयं जायते अन्यः मम दुःखम् आपातयेत् अन्यः मम पदार्थं गृह्णीयात् अन्यः मम किमपि कुर्यात् हानिं कुर्यात् इति अन्यस्मात् बिभेति यदा अन्यः न तिष्ठति भयमेव नास्ति अद्वैते भयं नास्ति अद्वैते भयं न अद्वैतमित्युक्ते अहम् एक एव अस्मि निश्चिन्तो भवामि कस्माच्चित् अपि भयं नास्ति द्वैते सति भयं न मुञ्चति भयरहितो न भवत्येव यावद्द्वैतमस्ति तावद् भयरहितो न भवत्येव अत एव अभयः अद्वितीयः अभयः इत्युक्ते अद्वितीयः अत एव तदेव उच्यते अद्वयः द्वैतं नास्ति इति ಅಬ್ಬಾ ತಡ್ಕೊಳ್ಳೋಕ್ಕಾಗ್ತಾ ಇಲ್ಲಪ್ಪ ಅದೇ ಸಮಾಪಯಾಮಿ ಏನಿದು ಇಷ್ಟು ಕಣ್ಣುಗಳು ಆಗ್ತಾ ಇಲ್ಲ ಅಧುನಾ ಈಗ ಸಮಾಪಯಾಮಿ ಪಾಠಂ ಸಮಾಪ್ಯ ವದಾಮಿ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ